इदं श्रीदक्षिणामूर्तये। बीजस्यान्ततिवाङ्कुरो जगतिदं प्रज्ञार्विकल्पं पुनः मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावीव विजृम्भयत्यपि महायोगिवयः स्वेच्छया। तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये। यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते।